श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकि रामायणं बालकांडं चतुस्त्रिंशः सर्गः। कृतोद्वाहे गते तस्मिन् ब्रह्मदत्ते च राघव। अपुत्रः पुत्रलाभाय पौत्रीमिष्टिमकल्पयत्। इष्ट्यां तु वर्तमानायां कुशनाभं महीपतिम्। उवाच परमोदारः कुशो ब्रह्मसुतस्तदा। पुत्रस्ते सदृशः पुत्र भविष्यति सुधार्मिकः। गाधिं प्राप्स्यसि तेन त्वं कीर्तिं लोके च शाश्वतीम्। एवमुक्त्वा कुशो राम कुशनाभं महीपतिम्। जगामाकाशमावेश्य ब्रह्मलोकं सनातनम्। कस्यचित्त्वथ कालस्य कुशनाभस्य धीमतः। जज्ञे परमधर्मिष्ठो गाधिरित्येव नामतः। स पिता मम काकुत्स्थ गाधिः परमधार्मिकः। कुशवंश प्रसूतोऽस्मि कौशिको रघुनन्दन। पूर्वजा भगिनी चापि मम राघव सुव्रता। नाम्ना सत्यवती नाम ऋचिके प्रतिपादिता। सशरीरा गता स्वर्गं भर्तारम् अनुवर्तिनी। कौशिकी परमोदारा प्रवृत्ता च महानदी। दिव्या पुण्योदकारम्या हिमवन्तम् उपाश्रिता। लोकस्य हितकार्यार्थं प्रवृत्ता भगिनी मम। ततोऽहं हिमवत्पार्श्वे वसामि नियतः सुखम्। भगिन्यां स्नेहसंयुक्तः कौशिक्यां रघुनन्दन। सा तु सत्यवती पुण्या सत्ये धर्मे प्रतिष्ठिता। पतिव्रता महाभागा कौशिकी सरितांबरा। अहं हि नियमाद्राम हित्वा तां समुपागतः। सिद्धाश्रममनुप्राप्तः सिद्धोऽस्मि तव तेजसा। एषा राम ममोत्पत्तिः स्वस्य वंशस्य कीर्तिता। देशस्य हि महाबाहो यन्मां त्वं परिपृच्छसि। गतोर्धरात्रः काकुत्स्थ कथाः कथयतो मम। निद्रामभ्येहि भद्रं ते मा भूद्विघ्नो ध्वनिहनः। निष्पन्दास्तरवः सर्वे निलीना मृगपक्षिणः। नैषेण तमसा व्याप्ता दिशश्च रघुनन्दन। शनैर्विसृज्यते सन्ध्या नभो नेत्रैरिवावृतम्। नक्षत्रतारागहनं ज्योतिर्भिरवभासते। उत्तिष्ठते च शीतांशुः शशिलोकतमोनुदः। ह्लादयन् प्राणिनां लोके मनांसि प्रभया स्वया। नैषानि सर्वभूतानि प्रचरन्ति ततस्ततः। यक्षराक्षससङ्घाश्च रौद्राश्च पिशिताशनाः। एवमुक्त्वा महातेजा विरराम महामुनिः।
साधु साध्विति ते सर्वे मुनयो ह्यभ्यपूजयन् कुशिकानामयं वंशो महान् धर्मपरः सदा ब्रह्मोपमा महात्मानः कुशवंश्या नरोत्तमाः विशेषेण भवानेव विश्वामित्रमहायशः कौशिकी सरितां श्रेष्ठा कुलोद्योतकरी तव मुदितैर्मुनिशार्दूलैः प्रशस्तः कुशिकात्मजः निद्रामुपागमच्छ्रीमान् अस्तङ्गत इवांशुमान् रामोऽपि सह सौमित्रिः किञ्चिदागतविस्मयः प्रशस्य मुनिशार्दूलं निद्रां समुपसेवते। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 34 सर्गः।